प्रातरग्निं प्रातरिन्द्रकं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगं पोषणं ब्रह्मणस्पतिम् प्रातः सोममुतरुद्रकं भवेम प्रातर्जितं भगमुग्रकं भवेम वयम् पुत्रमुदितेर्यो विधत्ता आर्द्रश्चिद्यं मन्यमानस्तुरश्चित् राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भग सत्यराधः भगेमान्दियमुदवदन्नः भगप्रणो जनय गोभिरश्वैः भगप्रणभिर्नृवन्तस्याम उदेदानीं भगवन्तस्याम उत प्रपितोदमध्ये अह्ना उदोदितामघवन् सूर्यस्य वयम् देवानागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवाः तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्वैज्यो हवीमि तन्नो भग पुरहेता भवेह समद्धरायोषसो नमन्त दधिक्रावेव शुचये पदाय अर्वाचीनम् वसुविधम् भगन्नः रथमिवाश्वाभाजिनः वहन्तो अश्वावतेर्गोमतेर्नौषासः वीरवते सदमुत्सन्तु भद्राः घृदन्दुहाना विश्वतः प्रपीनाः योऽयम् पादस्वस्तिभिः सदानः यो माग्ने भाग्यनकम् सन्तमसा भागम् चिकीर्षति अभागमग्ने तङ्कुरमामग्ने भागिनम् कुरु भाग्यदेवतायै नमः। ओम्।